रामराज्यस्य बुद्धिमत्ता। श्रीरंगपुरस्य समीपे वज्राणां खनिः अस्ति इति वार्ता प्रसृता। सर्वाभ्यः दिग्भ्यः वज्रपरीक्षकाः तत्र आगताः, कर्मकराः चापि आगताः। अतः तत्र गृहाणाम् अभावः विशेषतः उत्पन्नः। एवं स्थिते रामराजः नाम कश्चित् तं ग्रामम् आगतवान्। भाटकगृहान्वेषणार्थं सः बहुधा अटितवान्। किञ्चन गृहं रिक्तम् अस्ति इति ज्ञातवान् सः गृहस्वामिना मिलितवान्। गृहस्वामी, भवता भाटकरूपेण 500 रूप्यकाणि दातव्यानि, वर्षानन्तरं गृहं रिक्तीकरणीयं च इति उक्तवान्। एषः प्रस्तावः रामराजाय न अरोचत, अतः सः गृहस्वामिनं पृष्टवान्। अहो, विचित्रम् एतत्, अनुचितम् एतत्। भवतु, मम कश्चन सन्देहः अस्ति। वर्षानन्तरं यदि गृहं रिक्तं न करिष्यामि तर्हि किं करिष्यति भवान् इति। मम कथने अनौचित्यं किम् अस्ति? ममापि गृहस्य आवश्यकता कदा भवेत् इति वक्तुं न शक्नोमि। मम ज्येष्ठः जामाता सकुटुम्बम् अत्र आगन्तुम् इच्छति इति वार्ता। वासनियमः न कृतः चेत् ये गृहे वसन्ति ते मया सूचिते समये गृहं रिक्तं न कुर्युः। अतः मया वाससम्बन्धस्य सन्धेः प्रस्तावः कृतः। आवयोः सन्धिः अपि लिपिबद्धः भवतु। वर्षानन्तरं भवता सन्ध्यानुगुणं गृहं न परित्यक्तं चेत् प्रतिमासं 2000 रूप्यकाणि दातव्यानि भविष्यन्ति इति उक्तवान् गृहस्वामी। तदा रामराजः किञ्चिद्दिव कोपेन, भवतः कथनां ज्ञायते यत् जामाता वर्षाभ्यन्तरे न आगच्छेत् इति। वर्षं यावत्तु अहं वासं करिष्यामि, वर्षानन्तरं यदि गृहस्य आवश्यकता भवतः न भवेत् तर्हि पुनश्च भवान् एतद् गृहं भाटकार्थं मह्यम् एव दास्यति वा इति पृष्टवान्। तदा गृहस्वामी, आनन्देन दास्यामि, किन्तु नूतनः सन्धिः रचनीयः भविष्यति इति उक्तवान्। अनन्यगतिकया रामराजः एतं नियमम् अङ्गीकृतवान्। ततः सन्धिपत्रं सज्जीकृतम्। अनन्तरं रामराजः पत्नीपुत्रैः सह तत्र वासम् आरब्धवान्। 9 अतीताः। कदाचित् गृहस्वामी राजकुमारसमीपम् आगत्य उक्तवान्, भवान् प्रतिमासं समये भाटकं ददाति, अतः अहं सन्तुष्टः अस्मि इति। रामराजः अपि, एतादृशं सुन्दरं गृहं भाटकार्थं प्राप्तवान् अहम् अपि सन्तुष्टः अस्मि, अत्र एव स्थातव्यम् इति मम इच्छा इति उक्तवान्। आवयोः सन्धेः नियमं स्मरति खलु भवान् इति पृष्टवान् गृहस्वामी। स्मरामि एव, यदि भवतः वासार्थम् एव एतद् गृहम् आवश्यकं भवेत्, यदि वा भवतः जामाता वासार्थम् अत्र आगच्छेत् तर्हि एव खलु मया गृहं परित्यक्तव्यम्। इदानीं तु तादृशी स्थितिः नास्ति, अतः मया गृहं परित्यक्तव्यम् अपि नास्ति इति उक्तवान् रामराजः। वर्षात्मकस्य कालस्य निमित्तं 500 भाटकं निश्चितम् आसीत्। सन्धौ प्रस्तावितः कालः आगामिमासे समाप्तिं गमिष्यति। अनन्तरम् अपि भवान् अत्रैव वासं कर्तुम् इच्छति चेत् नूतनः सन्धिः अङ्गीकरणीयः। अग्रिमे वर्षे प्रतिमासं 600 दातव्यानि, तदनुगुणं नूतनं सन्धिपत्रं लिखित्वा दातव्यं च इति उक्तवान् गृहस्वामी। एतत् श्रुत्वा नितरां दिग्भ्रान्तः रामराजः कोपेन, एतत् अन्याय्यम्, अहो, एकवर्षाभ्यन्तरे एव भाटके 100 वृद्धिः, किम् एतत् उचितम्? कृपया 25 केवलं वर्धयतु। एतेन लोके न्यायः इतोपि जीवति इत्येतत् प्रमाणीकृतं भवति। अन्यथा भाटकं कथं न्यूनीकरणीयम् इति अहं जानामि एव इति उक्तवान्। रामराजस्य वचनं श्रुत्वा कुपितः भूत्स्वामी, यत् वक्तव्यम् आसीत् तत् उक्तवान् अस्मि, इतः परं भवतः इच्छा इति वदन् ततः वेगेन गतवान्। गृहस्वामिना सह प्रवृत्तं कलहं श्रुत्वा रामराजस्य पत्नी पतिम् उद्दिश्य, किमर्थं वृथा विवादः? अस्मिन् ग्रामे गृहाणाम् अभावः अस्ति, भाटकं न्यूनं कारयितुं भवान् न शक्नोति, अतः नूतनं सन्धिं करोति चेत् एव वरम् इति उक्तवती। रामराजः एतत् श्रुत्वा अपि मौनम् आश्रितवान्।
वर्षात्मकः कालः अतीतः। ततः कदाचित् गृहस्वामी रामराजम् उक्तवान्, नूतनं सन्धिपत्रं करणीयम्, अन्यथा गृहं वा परित्यक्तव्यम्। उभयम् अपि न क्रियते चेत् प्रतिमासं 2,000 रूप्यकाणि दातव्यानि भविष्यति इति। रामराजः न गृहं परित्यक्तवान्, न वा नूतनं सन्धिपत्रं लिखित्वा दत्तवान्। अतः द्वितीयवर्षस्य प्रथमे मासे 2,000 रूप्यकाणि भाटकरूपेण सह दत्तवान्। द्वितीये मासे 600 रूप्यकात्मकस्य भाटकस्य दानम् अङ्गीकुर्वन् सः तदनुगुणं सन्धिपत्रं लिखित्वा दत्तवान्। एतत् सर्वं दृष्ट्वा रामराजस्य पत्नी पतिम् उद्दिश्य उक्तवती, कथञ्चित् सन्धिपत्रं कारितम्? तत् एव मासात् पूर्वं यदि कारितं स्यात् तर्हि 1,400 रूप्यकाणि सञ्चितानि अभविष्यन् इति। पत्न्याः वचनं श्रुत्वा हसन् रामराजः, मूर्खा भवती, मम बुद्धिमत्ता कथं ज्ञायते भवत्या? पूर्वमेव सन्धिपत्रं यदि कारितं स्यात् तर्हि गृहस्वामी प्रतिमासं 100 रूप्यकाणि अधिकतया प्राप्नुवन् सन्तोषम् अनुभूतवान् स्यात्, किन्तु मया सन्धिपत्रस्य दाने विलम्बः आचरितः इति कारणतः गृहस्वामिना प्रतिमासं प्राप्तव्ये धने 1,400 रूप्यकाणां न्यूनता जाता। प्रतिमासं तावद्धनं न्यूनता प्राप्यते इत्यतः गृहस्वामिना इदानीं खेदः अनुभूयते, अतः तथा आचरितवान् अहम् इति उक्तवान्। पत्युः एतादृशीं बुद्धिमत्तां दृष्ट्वा हसनीयं वा रोदनं करणीयं वा इत्येव न ज्ञातवती रामराजस्य पत्नी। समाप्तः।